द्वात्रिंशः सर्गः सा सीता तच्चिरोदृष्ट्वा तच्चर्मुखमुत्तमं सुग्रीवप्रतिसंसर्गम् आख्यातं च हनुमता नयने मुखवर्णं च भर्तुस्तत्सदृशं मुखं केशान् केशान्तदेशं च तं च चोडामणिं शुभम् एतै सर्वैरविज्ञानैरविज्ञाय सुदुःखिता विजगर्हेत्रकैकेयीं क्रोशन्ति कुररी यथा सकामा भवकैकेयी हतोयं कुलनन्दनः कुलमुत्सादितं सर्वं त्वया शीलया आर्येण किं नु कैकेय्याः कृतं रामेण विप्रियं यन्मया चेरवसनं दत्वा प्रव्राजितो वनम् एवमुक्त्वा तु वैदेहीवेपमाना तपस्विनी बाला चिन्नातु कदली यथा सा मुहूर्तात् समाश्वस्य परिलभ्यातजतनां तच्चिरसमपस्ताय विललापायतिक्षणा हतास्मि माबाहो वीरव्रतमनुव्रत इमां ते पश्चिमावस्थां गतास्मि विधवा कृता प्रथमं मरणं नार्य भर्तुर्वै गुण्यमुच्यते सुवृत्तः साधुवृत्तायाः संवृत्तस्त त्वं ममाग्रतः महद्दुःखं प्रपन्नाय शोकसागरे यो हि मामुद्यतस्रातुं सोऽपि त्वम् विनिपातितः सा श्वश्रोर्म कौसल्या त्वया पुत्रेण राघव वत्सेनेव यथा धेनोर्विवत्सा वत्सलाकृता विवत्सा वत्सलाकृता उद्दिष्टम् दीर्घमायुस्ते दैवज्ञैरपि राघव अनृतं वचनं तेषाम् अल्पायुरसी राघव अथवा नश्यति प्रज्ञा प्राज्ञस्यापि सतस्तव पचत्येनं तथा कालो भूतानां प्रभवो यहम् अदृष्टं मृत्युमापन्नः कस्मात् त्वं न्यशस्थवेदृष्टं मृत्युमापन्नः तस्मात् त्वं नयशास्त्रवित् व्यसनानामुपायज्ञः ह्यसि वर्जने तथा त्वं सम्परिष्वज्य रौद्रयाति नृशंसया कालरात्र्या ममाच्छिद्यहृतकमललोचन इह शेषे शे महाबाहो मां विहाय तपस्विनीं प्रियामिव यथा नारीं पृथिवीं पुरोषर्षभ अर्चितं सततं यत्नाद्गन्धमाल्यैर्मया तव इदं ते मत्प्रियं वीरधनुकाञ्चनभूषितम् पित्रा दशरथेन त्वम् श्वशूरेण ममानघ सर्वैश्च पितृभिः सार्धम् नूनम् स्वर्गे समागतः देवी नक्षत्रभूतं च महत्कर्म कृतं यथा तथा पुण्यम् राजर्षिवंशं त्वमात्मन समुपेक्षसे किं मां न प्रेक्षसे राजन् किं वा न प्रतिभाषसे बालां बालेन सम्प्राप्तां भार्यां मां सहचारिणीं संश्रुतं गृह्णतापाणिं चारिष्यामीति यत्त्वया स्मर स्तनय मामपि दुःखिता कस्मान् मामपहायत्वं गतो गतिमताम्बर अस्माल्लोकादमं लोकं त्यक्त्वा मामपि दुःखितां कल्याणैरुचिरं गात्रं परिष्वक्तं मयैव तु क्रव्यादैस्तच्च शरीरं ते नूनं विपरिकृष्यते अग्निष्टोमादिभिर्यज्ञैर् इष्टवानाप्तदक्षिणैः अग्निहोत्रेण संस्कारं केन त्वं न तु लप्स्यसे प्रव्रजामुपपन्नानां त्रयाणामेकमागतम् परिप्रेक्ष्यति कौसल्या लक्ष्मणं शोकलालसा सत्तस्या परिपृच्छन्त्या वधं मित्रबलस्य ते तव चाख्यास्यते नूनं निशायां रक्षसैर्वधं सा त्वां सुप्तं हतं ज्ञात्वा मां च रक्षो गृहं गताम् हृदयेनावदीर्णेन न भविष्यति राघव मम हेतोरणार्याया अनघपार्थिवात्मजः रामः सागरमुत्तीर्य वीर्यवान् गोष्पदेहतः अहं दाशरतेनोढा मोहात्स्वकुलभंसनी आर्यपुत्रस्य रामस्य भार्या मृत्यो रजायत नूनमन्यां मया जातिं वारितं दानमुत्तमम् याहमद्यैव शोचामि भार्या सर्वातिथेरिह साधुधा साधुघातय मां क्षिप् रामस्योपरि रावण समानय पतिं पत्न्या गुरु कल्याणमुत्तमम् शिरसा मे शिरश्चास्य कायेन योजय रावणानुगमिष्यामि गतिं भक्तोर्महात्मनः इतिवदुःखसन्तप्ता विललापायतिक्षणा भर्तुः शिरो धनुश्चैव ददर्शजनकात्मजा एवं लालप्यमानायां सीतायां तत्र राक्षसः अभिचक्रामभर्तारम् अनीकस्तकृताञ्जलिः विजयस्वार्यपुत्रेति प्रसाद्य च न्यवेदयदनुप्राप्तं प्रहस्तं वाहिनीपतिम् अमात्यैसहितः सर्वैः प्रहस्तस्त्वामुपस्थितः तेन दर्शनकामेन अहं प्रस्थापितप्रभो नो नमस् ते राजभावात् क्षमान्वित किञ्चिदात्यैकं कार्यं तेषां त्वं दर्शनं कुरु एतच्छ्रुत्वा दशग्रेव राक्षसप्रतिवेदितम् अशोकवणिकां त्यक्त्वा मन्त्रिणां दर्शनं ययौ स तुः सर्वं समर् यैव मन्त्रिभिकृत्यमात्मनः सभां प्रविश्य विदधे विधित्वा रामविक्रमम् अन्तर्धानं तु तच्छीर्षम् तच्छ कार्मुकमुत्तमम् जगामरावणस्यैव निर्याणसमनन्तरम् राक्षसेन्द्रस्तु तैः सार्धम् मन्त्रिभिरभीमविक्रमैः समर्थयामास तदा रामकार्यवियम् रामकार्यविनिश्चयम् अवेदोरस्थितान् सर्वान् भलात्यक्षान् हितैषिणः अब्रवित्कालसदृशं रावणो राक्षसाधिपः शीघ्रं भेरीनिनादेन स्फुटं कोणाहतेन मे समानयध्वं सैन्यानि वक्तव्यं च न कारणं ततस्ततेति प्रतिगृह्य तदैव दूतः सहसा महद्बलम् सगत न्यवेदयन भर्तरी युद्ध कांक्षिणी इत्याशे श्रीमद् रामायणे वाल्मीकि काव्ये युद्धकांडे द्वात्रिंशः सर्गः